श्री समर्थाथर्व शीर्षम अथ श्री अक्कलकोटि स्वामी समर्थाथर्व शीर्षम अथ ध्यानम। ओम ध्यायेच्छान्तं प्रशान्तं कमलनयनं योगिराजं दयालुं स्वामी मुद्रासनस्थं विमलतनुयुतं मंदहास्यं कृपालं दृष्टिक्षेपो हि यस्य हरति स्मरणा पापजालोगसंगम भक्तानां स्मर्तु गामी जयति सविदत् केवलानंदम कंदम। हरि ओम नमः श्री स्वामी समर्थाय परमहंसाय दिव्य रूप धारिणे नमः श्री पादश्रिया वल्लभावतार धारिणे नमः श्रीमन नरसिंह सरस्वत्यावतार धारिणे नमः कर्दलीवन वासिने नमो वदुताय स्वेच्छाचारिणे नमः कैवल्यानंद सच्चिदानंद स्वरूपिणे त्वं परम तत्त्वमयः त्वत्त्वमस्यादि महावाक्यैः संबोधितः त्वं पृथिव्यादि पंचमहाभूतः स्वरूपः त्वं अष्टधा प्रकृति पुरुषात्मकः त्वं चराचरः साक्षिः त्वं ज्ञाप्तिमयस्त्वं पूर्णानन्दमयः त्वं मूलाधारादि षट्चक्रस्थित दैवतात्मकः सर्वं जगदे तत्त्वतो जायते त्वयि विद्यते त्वयि लीयते त्वामहं ध्यायामि नित्यं पाहि मां त्वं प्राच्यां पाहि प्रतीच्यां पाहि दक्षिणातात् पाहि उत्तरस्यां पाहि ऊर्ध्वात् पाहि अधस्तात् पाहि सर्वतः पाहि पाहि मां भयेभ्यः त्राहि मां संसार महाभयात् मामुद्धर शरणागतोऽस्मि त्वाम् अजानुबाहुं गौरांग दिव्य कौपीनधारिणं तुलसी बिल्व पुष्पादि गंधदैवैः सुपूजितं भक्तोद्धारक ब्रीदं च स्मरते भक्ता तारकं ध्यायामि हृदयाकाशो सच्चिदानन्दरूपिणं स्वामी समर्थ इति महामन्त्रः महाभय विनाशकः नादानुसन्धाने स्वामीति जप्त्वा पापजालं प्रणश्यति स्वस्वरूपानुसन्धाने स्वामीति जप्ता सच्चिदानंद प्राप्नोति आत्मसाक्षात्कार भवति। नमाम्यहं दिव्यरूपं जगदानन्ददायकं महायोगेश्वरं वन्दे ब्रह्मा विष्णु महेश्वरं शक्तिं गणपतिं चैव सर्वदेवमयं भजे कृपालु भक्तवरदं वन्देऽहं सर्वसाक्षिणं दत्तात्रेयाय विद्महे परमहंसाय धीमहि तन्नो स्वामी प्रचोदयात्। ओम शांतिः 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 सुशांतिर्भवतु। अवधूत चिंतन श्री गुरुदेव दत्त स्वामी समर्थार्पणमस्तु। सर्वेपि सुखिनः सन्तु सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखमाप्नुयात् इति श्री स्वामी समर्थ अथर्व शीर्षं संपूर्णम्।